ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत। अथ त्रिंशोऽध्यायः। विदुरोवाच ये त्वया भीता ब्रह्मन् स्युतः प्राचीनवर्षः ते रुद्रगीतेन हरिं सिद्धिमापुः प्रतोष्यकाम् किं बार्हस्पतेः परत्रवाथ कैवल्यनाथ प्रियपार्श्ववर्तिनः आसाद्य देवं गिरिशं यदृच्छया प्रापुः परं नूनमथ प्रचेतसः। मैत्रेय उवाच प्रसेतसोऽन्तरुदधौ पितुरादेशकारिणः जपयज्ञेन तपसा पुरञ्जनमतोषयन् दशवर्षसहस्रान्ते पुरुषस्तु सनातनः तेषामाविरभूत् कृच्छ्रं शान्तेन समयन रुचा सुपर्णस्कन्दमारूढो मेरुशृङ्गमिवाम्बुधः पीतवासा मणिग्रीवः कुर्वन् भीतिमिरादिशः काशीषडुना कनकवर्णविभूषणेन भ्राजतकपोलबदनो विलसद्किरीटः अष्टायुधैरनुचरेर्मुनिभिः सुरेन्द्रैः रासेवितो गरुडकिन्नरगीतकीर्तिः पीनायताष्टभुजमण्डलमध्यलक्ष्म्या श्रिया परिवृतो वनमालयाद्यः बर्हिष्मता पुरुष आशुतान् प्रपन्नान् पर्जन्यनादरुतया सगृणावलोकः। श्रीभगवानुवाच वरं प्रणीत्वं भद्रं वो यूयं मे नृपनन्दनाः सौहार्देन पृथग्धर्मास्तुष्टोऽहं सौहृदेन वः यो नुस्मरति सन्ध्यायां युष्माननुदिनं नरः तस्य भ्रातृस्वात्मसाम्यं तथा भूतेषु सौहृदम् ये तु मां रुद्रगीतेन सायं प्रातः समाहिताः स्तुवन्त्यहं कामवरान् दास्ये प्रज्ञां च शोभनां यज्जूयं पितुरादेशाय मग्रहीष्टा मुदान्विताः अथो वा उशते कीर्तिर्लोकाननुभविष्यति भविता विश्रुतः पुत्रो नवमो ब्रह्मणो गुणैः एतामात्मवीर्येण त्रिलोकीं पूरयिष्यति कण्डो प्रम्लोचया लब्धा कन्याकमललोचना तां चापवितां जगृहुर्भूरुहा नृपनन्दनाः क्षुत्क्षामाया मुखे राजा सोमः पीयूषवर्षिणीं देशिनीं रोदमानाय निदधे सदयान्वितः प्रजा विसर्ग आदिष्टा पित्रा मामनुवर्तता तत्र कन्याम्बरारोहां तामुद्वहतमाचिरम् अपृथग्धर्मशीलानां सर्वे समूहसु मध्यमा अपृथग्धर्मशीलेयं भूयात्पत्न्यर्पिताशया दिव्यवर्षसहस्राणां सहस्रमतौजसः भौमान् भोक्ष्यथ भोगान् वै दिव्यांशानुग्रहान् मम अथ मय्यनपायिन्या भक्त्या पक्वगुणाशयाः उपयास्यथ मद्धामय निर्विद्य निरयादतः गृहेष्वाभिशतां चापि पुंसां कुशलकर्मणां मद्वार्तायातयामानां न बन्धाय गृहामताः न व्यवदहृदये यज्ञो ब्रह्मैतद्ब्रह्मवादिभिः न मुह्यन्ति न शोचान्ति न रिष्यन्ति यतो गताः। मैत्रेय उवाच
एवं ब्रुवाणं पुरुषार्थभाजनं जनार्दनं प्राञ्जलयः प्रचेतसः तद्दर्शनाद्वस्ततमो मला गिरा गृढन् गदया सुरित्तमं प्रचेतसौचु नमो नमः क्लेशविनाशनाय निरूपितोदारगुणाह्वयाय मनोवचो वेगपुरोजवाय सर्वाक्षमार्गैरगतात्वने नमः शुद्धाय शान्ताय नमः स्वनिष्ठय मनस्य पार्थं विलसद्वयाय नमो जगत्स्थानलयोदयेषु गृहीतमाय गुणविग्रहाय नमो विशुद्धसत्वाय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसात्वतां नमः कमलनाभाय नमः कमलमालिने नमः कमलपादाय नमस्ते कमलेक्षण नमः कमलकिञ्जल्काय पिशङ्गामलवाससे सर्वभूतनिवासाय नमो युक्ष्महिषाक्षणे रूपं भगवता त्वेताय दशेशक्लेशसमुक्षयम् आविष्कृतं न क्लिष्टानां किमन्यतनुकम्पितम् एतावत्त्वं हि विभुभिर्भाव्यं दीनेषु वत्सलैः यदनुस्मर्यते काले स्वबुद्ध्या भद्ररन्दन येनोपशान्तिर्भूतानां क्षुल्लकानामपि हताम् अन्तर्हितोऽन्तर्हृदये कस्मान्नो वेदनाशिषः असावेव परस्माकं मीप्सितो जगतः पते प्रसन्नो भगवानेशा मपवर्गगुरुर्गतिः वरं प्रणीमयेथापि नाथ त्वत्परतः परात् नयन्तस्त्वद्विभूतीनां सोऽनन्त इति गीयसे पारिजातेन्द्रसा लभते सारङ्गोऽन्यन्न सेवते त्वदङ्घ्रिमूलमासाद्य साक्षात् किं किं प्रणीमहि यावत्ते मायया पृष्टा भ्रमामय्यकर्मभिः तावत् भवत्प्रसङ्गानां सङ्गाश्चान्नो भवे तुलयामलवेनापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः यत्रेट्यन्ते कथामृष्टास्तृष्णाया प्रशमो यतः निर्वैरं यत्र भूतेषु नुद्वेगो यत्र कश्चन यत्र नारायणः साक्षात् भगवान्यासिनां गतिः संस्तूयते सत्कथासु मुक्तसङ्गैः पुनः पुनः तेषां विचरतां पदव्यां तीर्थानां पावनेच्छया भीतस्य किं न रोचेत तावकानां समागमः वयं तु साक्षात् भगवन् भवस्य प्रियस्य सख्यो क्षणसङ्गमेन शुतुश्चिकितस्य भवस्य मृत्युर्विषक्तमं त्वाद्यगतिं गता स्मः यन्न स्वधीतं गुरवा प्रसादिता विप्राश्च वृद्धाश्च सदानुवृत्त्या आर्यानतासु हृदो भ्रातरश्च सर्वाणि भूतान्यनसूययैव यन्न सुतप्तं तपयेतदीश निरन्तरं कालमदभ्रमप्सु सर्वं तदेतत्पुरुषस्य भूम्नो वृणीमहे ते परितोषणाय मनो स्वयंभुर्भगवान् भवस्य येनेतपोज्ञानविशुद्धसत्त्वः अदृष्टपारा अपि यन्महिम्नः स्तुवन्त्यथो त्वात्मसमं गृणीमः नमः समाय शुद्धाय पुरुषाय पराय च वासुदेवाय सत्वाय तुभ्यं भगवते नमः मैत्रेय उवाच इति प्रचेतोभिरविष्टुतो हरिः प्रीतस्तथेत्याह शरणीयवत्सलः अनिच्छतां यानमतृप्तचक्षुषां ययौ स्वदामानपवर्गवीर्यः अथ निर्याय सलिलात्
प्रचेतस उदन्वतः भिक्षाकुप्यन्त्रुमैच्छन्नां गां गां रोद्धोम्यो श्रितैः ततोऽग्निमारुतौ राजन् न मुञ्चन्मुखतो रुषा महिं निर्विरुदं कर्तुं संवर्तकैवाद्यये भस्मसात् क्रियमाणां स्थान् द्रुमान् वीक्ष्य पितामहः आगतः समयामास पुत्रान् वरिष्मतो नयैः तत्रावशिष्टा ये वृक्षा भीताद्वैतरं तदा उज्जारुस्ते प्रचेतोऽभ्य उपदिष्टा स्वयंभुवा ते च ब्रह्मणादेशान् मारिषामुपयेमिरे येषां महदवज्ञानादजन्यजनयो निजः चाक्षुषे त्वन्तरे प्राप्ते प्राक्सर्गे कालविधृते यः ससर्ज प्रजायिष्ठः सदक्षो दैवचोदितः यो जायमानः सर्वेषां तेजस्तेजस्विनां रुचा स्वयोपादत्तदाक्षाच्च कर्मणां दक्षमां ब्रुवन् तं प्रजा सर्गरक्षायै मनादिराभिषिच्य च युयोजायुजेनांश्च स वै सर्वप्रजापतिर्नों जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 300 अध्यायः।